जब जुड़े लोग से लोग वोट से वोट बने तब लोकतंत्र का सिस्टम मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन मतदाता जंक्शन हैशटैग मतदाता जंक्शन मतदाता जंक्शन हैशटैग मतदाता जंक्शन। हमारे लोकतंत्र की गौरवशाली यात्रा में निर्वाचन आयोग की महत्वपूर्ण भूमिका रही है। निर्वाचन आयोग द्वारा मतदाताओं में जागरूकता बढ़ाने के लिए टैगलाइन चुनाव का पर्व देश का गर्व अत्यंत प्रेरक है। जिस सफलता के साथ हमारे देश की चुनाव प्रक्रिया में आधुनिक टेक्नोलॉजी का उपयोग किया गया है वो विश्व के सभी लोकतांत्रिक देशों के लिए एक मिसाल है। महिलाओं, दिव्यांगजनों, वरिष्ठ नागरिकों, सुदूर क्षेत्र में बसे जनजातीय समुदाय के लोगों और समाज के वंचित वर्गों द्वारा मतदान को प्रोत्साहित किया गया है। निर्वाचन आयोग द्वारा शिक्षा मंत्रालय के सहयोग से पाठ्यक्रमों में इलेक्टोरल लिटरेसी को शामिल करना विद्यार्थियों को नागरिकता के एक अत्यंत महत्वपूर्ण कर्तव्य के प्रति सजग बनाने में सफल सिद्ध होगा। नमस्कारः मित्राणि, सद्य एव भवद्भिः श्रुताः माननीय राष्ट्रपतेः काश्चन प्रोत्साहिन्यः वार्ताः। मित्राणि, मतदाता जंक्शन इति कार्यक्रमस्य माध्यमेन वयं निरन्तरं प्रचारं कुर्मः यत् देशस्य मतदातारः जागरूकाः, स्मार्ट् अर्थात् चतुराः अपि भवेयुः। आम्, स्मार्ट् वोटर अर्थात् चतुरः मतदाता इति। अद्यतनीये कार्यक्रमे वयम् अस्मिन् विषये विस्तरेण चर्चां करिष्यामः। नमस्ते मित्राणि, अद्य वयं मतदाता जंक्शन इति कार्यक्रमस्य 11तमं प्रकरणं प्राप्तवन्तः। अतः आशास्ति यत् भवन्तः सर्वे अधुनावधि स्मार्ट् मतदातारः तु अभवन्नेव। स्मार्ट् मतदाता कः तथा च स्मार्ट् मतदाता इति भवितुं किमर्थम् आवश्यकता अस्ति, केचन महाविद्यालयस्य छात्राः एतस्य विषये चर्चां कुर्वन्ति। अतः भवन्तः महाविद्यालयं प्रति नयामः। वयं ज्ञातुं प्रयत्नान् न कुर्मः यत् स्मार्ट् मतदाता कथं भवेम, तथा च एतदर्थम् अस्माकं कृते के प्रयत्नाः क्रियन्ते। निदे, अस्माकं सर्वेषां हस्तेषु स्मार्ट् दूरभाषायन्त्राणि सन्ति। तर्हि कथं स्मार्ट् इति भवितुं शक्नुयाम् अभय? एतत् ज्ञातुं वयम् अस्माकं महाविद्यालयस्य निर्वाचनसाक्षात्कारसमूहं प्रति गच्छामः, यत्र अद्य अस्माकं राजनीतिशास्त्रस्य प्राध्यापकः तथा च आकाशवाण्याः मतदातृजागरूकता कार्यक्रमस्य मतदाता जंक्शन इत्यस्य सूत्रधारः अपि उपस्थिताः भविष्यन्ति। मित्राणि, यथा अभयः अवदत्, अद्य अहमपि अस्य महाविद्यालयस्य निर्वाचन साक्षरता समूहं प्राप्तवान् अस्मि। भवन्तोऽपि अस्माभिः सह सम्बद्धाः भवन्तु। एवं प्रतीयते यत् भवतः प्राध्यापकमहोदयः किमपि अतीव महत्त्वपूर्णं वदति। शृणुमः तावत्। नमस्काराः मित्राणि, अद्य अस्मिन् निर्वाचन साक्षरता समूहे वयं समागताः यतः वयं ज्ञातुमिच्छामः यत् कः स्मार्ट् मतदाता इति वक्तुं शक्यते। आम् महोदय। भारतस्य निर्वाचन आयोगः देशस्य यूनां मतदानेन सह सम्बद्धतायै नूतनान् प्रयत्नान् कुर्वन् अस्ति। अतः आयोगेन प्रत्येकं विद्यालयाय महाविद्यालयाय च परामर्शः प्रदत्तः अस्ति यत् येषां छात्राणां वयः 17 वर्षाणि पूर्णानि करोति तेषां नामानि मतदातृसूचौ समाविष्टानि कुर्वन्तु, पञ्जीकरणार्थं मार्गदर्शनं कुर्वन्तु, प्रोत्साहयन्तु च। एवं यथैव ते 18 वर्षीयाः भवन्ति सत्वरमेव तेषां नामानि मतदातृसूचौ पञ्जीकृतानि भवन्ति। ततः एपिक् अर्थात् इलेक्टोरल फोटो आइडेंटिटी कार्ड इति मतदातृपरिचयपत्रं तेषां हस्तेषु आगच्छति। भवान् सर्वथा सम्यक् वदति महोदय। वयमपि मतदाता जंक्शन इति कार्यक्रमस्य माध्यमेन निरन्तरम् एतत् सम्बद्धां प्रत्येकं सूचनां यच्छामः। अहमत्रापि पुनः वक्तुमिच्छामि यत् मतदातृपञ्जीकरणार्थं भवन्तः भारतीयनिर्वाचनायोगस्य जालपुटे www.ecin.in
eci.gov.in इत्यस्मिन् नोदनं कृत्वा पञ्जीकरणसम्बद्धाः सूचनाः प्राप्तुं शक्नुवन्ति तथा च सहजतया तस्य प्रपत्रं प्राप्तुं शक्नुवन्ति। सरलतया च षष्ठं पत्रम् इति पूरयित्वा भवन्तः निर्वाचनसूचिकायां स्वयमेव नामाङ्कनं कर्तुं शक्नुवन्ति। भवन्तः स्वस्य मोबैल् यन्त्रेऽपि वोटर् हेल्प्लैन् एप् इत्यस्य माध्यमेन मतदातृपञ्जीकरणस्य प्रक्रियां सम्पूर्णां कर्तुं शक्नुवन्ति। एतत् मोबैल् एप् एण्ड्रायड् iOS इत्येतयोः द्वयोः अपि समुपलभ्यते। एषा वस्तुतः अतीव उत्तमा सूचना अस्ति। भवद्भिः वेबसाइट्, मोबैल् ऐप् इत्येतयोः विषये सूचना प्राप्ता। एतेन सह भवन्तः छात्राः अपि सुनिश्चितं कुर्वन्तु यत् ये केनचित् कारणेन विद्यालयेन, महाविद्यालयेन वा न सम्बद्धाः सन्ति ते अपि मतदातृसूचौ पञ्जीकरणं कुर्वन्तु। यदि ते आवेदनपत्राणाम् उपयोगं न जानन्ति तर्हि समस्या नास्ति, यतोहि भारतस्य निर्वाचन आयोगेन एकः BLO अर्थात् बूथ स्तरीयः अधिकारी नियुक्तः भवति। तस्मादपि भवन्तः पत्रसङ्ख्या 6 इति गृहीत्वा आवश्यकप्रमाणपत्रैः सह पूरयितुं शक्नुवन्ति। कोऽपि प्रश्नः वा? महोदय, अहम् अभयः। मम प्रश्नः अस्ति यत् स्मार्ट् मतदाता कथं भवितुम् अर्हति? अभय, एतस्य उत्तरं यदि अहं ददामि चेत् सम्यक् भविष्यति वा? अवश्यं महोदयः। शृणु भ्रातः, वस्तुतः स्मार्ट् इति शब्दे यः S इति वर्णः आगच्छति तस्यार्थः अस्ति सक्षमः, M इत्यस्यार्थः मतदाता, A इत्यस्यार्थः अलर्ट् अर्थात् सतर्कमतदाता, R इत्यस्यार्थः रिस्पान्सिबल् अर्थात् उत्तरदायी तथा च T इत्यस्यार्थः टेक् सेवी मतदाता। देशस्य उत्तरदायी नागरिकत्वेन भवते निर्वाचनायोगस्य सर्वेषां महत्त्वपूर्णानां तन्त्रांशानां विषये ज्ञानं भवेत्, यतोहि मतदातृभिः सम्बद्धानां प्रायः सर्वासां समस्यानां समाधानार्थं निर्वाचनायोगः अनेकानि आवेदनपत्राणि चालयति। एतेषु तन्त्रांशेषु एकः महत्त्वपूर्णः तन्त्रांशः अस्ति मतदाता सहायता रेखा ऐप् इति, यस्य माध्यमेन नूतनाः मतदातारः मतदातृसूचौ स्वनामानि समावेष्टुं शक्नुवन्ति। अपि च ये पूर्वतः एव मतदातारः सन्ति तेषां पञ्जीकरणविवरणेषु यथा चित्रे, पत्रसङ्केत इत्यादिषु किमपि परिष्कारं कर्तुम् इच्छन्ति तेऽपि 8मं पत्रं पूरयित्वा सहजतया एतत् कर्तुं शक्नुवन्ति। एतेन सह मतदातृसूचिकातः नामानि अपहर्तुमपि भवन्तः एतस्य अनुप्रयोगस्य उपयोगं कर्तुं शक्नुवन्ति। यदि कस्यचित् परिवारस्य सदस्यः म्रियते तर्हि मतदातृसूचिकातः तस्य नाम अपसारणम् उत्तरदायिनः नागरिकस्य कर्तव्यं भवति। भवन्तः 7मं पत्रं पूरयित्वा एतत् कर्तुं शक्नुवन्ति। एतत् सक्षम ऐप् इति किम् अस्ति महोदय? एतत् दिव्याङ्गानां तथा च वरिष्ठनागरिकाणां कृते समर्पितः तन्त्रांशः अस्ति। एतद्द्वारा दिव्याङ्गानां, वरिष्ठनागरिकाणां कृते गृहे एव मतदानस्य सुविधा प्रदीयते, तथा च मतदाता पारदर्शकरीत्या पूर्णगोपनीयतया च मतदानं कर्तुं समर्थः भवेत्, एतत् सुनिश्चीयते। एतस्य कृते निर्वाचनायोगेन दलं नियुक्तं भवति। एतदतिरिच्य दिव्याङ्गजनाः अपि सक्षम ऐप् इति माध्यमेन मतदातृसूचौ स्वनामानि योजयितुं पञ्जीकर्तुं शक्नुवन्ति। अहो, अतीव महत्त्वपूर्णा सूचना महोदय। अस्य विषये अहं पितामहम् अवश्यमेव सूचयिष्यामि। अहमिच्छामि यत् भवन्तः सर्वे सी-विजिल् इति तन्त्रांशस्य विषये ज्ञात्वा भवन्तः स्मार्ट् मतदातारः भवेयुः। एतस्य उपयोगेन भवन्तः निर्वाचनायोगाय तेषां जनानां विषये सूचनां दातुं शक्नुवन्ति,
ये मतदानस्य मतधनविनिमयम् अन्यत् किमपि प्रोत्साहनं वा दातुं वार्तालापं कुर्वन्ति वा प्रभावं ददति भवन्तः एतां सूचनाम् आयोगाय दातुं शक्नुवन्ति। भवन्तः भारतस्य निर्वाचनायोगस्य कर्णनेत्रं भवितुमर्हन्ति। महोदय, निर्वाचने अभ्यर्थीनां विषये सूचनार्थमपि च किमपि एप् इति अस्ति वा? आम्, नो योर् कैण्डिडेट् एप् KYC एप् इति एतस्य माध्यमेन भवन्तः स्वक्षेत्रस्य अभ्यर्थीनां विषये सम्यक् समीचीनाः च सूचनाः प्राप्तुं शक्नुवन्ति। भारतं देशः यत्र अधिकांशतः संख्यायां जनानां पार्श्वे स्मार्ट् दूरभाषयन्त्राणि सन्ति, यत्र सर्वेषाम् अनुप्रयोगानाम् उपयोगः अतीव सुलभतया कर्तुं शक्यते। आं महोदय, अधुना सामाजिकमाध्यमानां कालः प्रचलति। भारतस्य निर्वाचनायोगः इन्स्टाग्राम्, फेस्बुक्, यूट्यूब्, लिङ्क्डिन् इत्यादिषु सर्वेषु सामाजिकमाध्यमेषु सूचनां प्रयच्छति। भारतनिर्वाचनायोगस्य अस्मिन् समये यत् ध्येयवाक्यमस्ति तस्य भवन्तः अपि मया सह पुनरावृत्तिं कुर्वन्तु। नथिङ्ग् लैक् वोटिङ्ग्, ऐ वोट् फॉर् श्योर्। Nothing like voting, I vote for sure. अधुना राष्ट्रीय आदर्श व्यक्तित्वभूतः चलचित्र अभिनेता राजकुमार रावः सह भावी मतदातृभ्यः किं वदति इति शृणुमः। मैं वोट डालने जाऊंगा तो अपने दोस्त को भी खींच कर ले जाऊंगा। आप भी अपने साथ एक फ्रेंड, रिलेटिव, पड़ोसी या किसी भी परिचित को लेकर जाइए और ईच वन टीच वन कैंपेन का हिस्सा बनकर लोकतंत्र को मजबूत कीजिए। अस्माकं यूनां कृते च क्रीडा जगतः अपि एकः सन्देशः आगतः अस्ति। मैं छाया यादव, अर्जुन अवार्डी वेटलिफ्टर। यह सच है कि आज डिजिटल वर्ल्ड में हर चीज बहुत आसान हो गई है, तो आप आलस छोड़िए और आज ही अपना रजिस्ट्रेशन वोटर हेल्पलाइन ऐप पे कीजिए और अपना एपिक इलेक्टोरल फोटो आइडेंटिटी कार्ड बनवाइए और देश का जिम्मेदार नागरिक बनने के साथ साथ स्मार्ट वोटर भी बनिए। अतः श्रोतारः मतदातृसूचौ स्वनाम स्वपरिवारजनानां च नामानि समयेन एव पश्यन्तु। यदि कोऽपि दोषः अस्ति चेत् तस्य संशोधनं कुर्वन्तु। एताः काश्चन युक्तयः सन्ति याभिः भवन्तः भवत्यश्च स्मार्ट् मतदातारः उत्तरदायिनः नागरिकाः च भविष्यन्ति। अधुना श्रोतॄणां प्रश्नस्य समयः अस्ति। अद्यतनः प्रश्नः अस्ति, कस्य जालपुटस्य माध्यमेन भवन्तः निर्वाचनसूच्यां स्वपत्रसङ्केतम् अद्यतनं कर्तुं शक्नुवन्ति? प्रश्नं पुनः शृण्वन्तु यत् कस्य जालपुटस्य माध्यमेन भवन्तः निर्वाचनसूच्यां स्वपत्रसङ्केतम् अद्यतनं कर्तुं शक्नुवन्ति? श्रोतारः गताङ्कस्य विजेता अस्ति गुजरात राज्यस्य गोधरातः बरिया चन्द्रकान्त कुमारः रमेश भाई। विजेत्रे भवते भूरिशः शुभकामनाः। भारतीय निर्वाचनायोग पक्षतः प्रमाणपत्रं पुरस्कारं च भवतः पत्रसङ्केते शीघ्रमेव प्रेषयिष्यते। आगामी बुधवासरपर्यन्तं भवताम् उत्तरम् अस्माभिः अवश्यं प्राप्तव्यम्। कृपया भवतः नाम, पत्रसङ्केतं, दूरभाषसङ्ख्याम् अस्मभ्यं प्रेषयन्तु, येन भवतः प्रमाणपत्रं पुरस्कारं च भवतः सङ्केते प्रापयितुं शक्येत। भवन्तः अस्मभ्यं 9999031950 इति अस्यां वाट्सएप सङ्ख्यायां स्वस्य उत्तरं प्रेषयितुं शक्नुवन्ति। अस्तु, इदानीं कार्यक्रमावसानवेला। अग्रिमे अङ्के पुनः मेलिष्यामः नवीनसूचनाभिः सह। तावत्पर्यन्तं भवद्भ्यः सर्वेभ्यः नमस्काराः। जब जुड़े लोग से लोग वोट से वोट बने, तब लोकतंत्र का सिस्टम मतदाता जुड़ते जाए बने, तब ऐसा नया कनेक्शन मतदाता जंक्शन, मतदाता जंक्शन।